मृत्योया स्वयंभूद्भावो भीमातिशाः विश्वदर्शनिश्वरिस्सः वदनस्मद्वजप्रदनादुदेः भागस्तन्नवपरेतोऽस्मिदभकृत्वा विशस्य प्रदेतः तन्दामन्योक्तदुज्जिहीलाहोस्वादनः अयन्ते अस्युपमेक्ष्यर्वान् प्रतीचेन सहुरे विश्वधायः मन्यो वज्रन्नभिमामाववृत्स्वहना वदस्योऽन्दतपोऽध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि जुहोमिते धरणम् मध्वो अग्रमुभावुपांशु प्रथमाभिभावा त्वया मन्यो सरधमारुजन्तो अर्षमाणा सदृशिता मरुत्वः तिग्मेशभायुधारम् दिशानाभिप्रयो धुनरो अग्निरूपाः अग्निरिव मन्यात्विषितः सहस्वरेणानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभजस्व वेदो निमानो विमृधो नदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् रुनन् प्रमुरनन् प्रेहि शत्रूनो उग्रन्थे भाजो नन्वारुरुद्रे वसीवसन्नयसजेकजत्वम् एको बहूनामसि मन्यवेलितो विषं युतजे संधिजाति अकृत्वरुक्त्वया ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयं च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारया अभितिष्ठपृतन्यतः अधरे सन्तु शत्रवः इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदीधरतु ध्रुवदेवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारां ज्वलन्तीं धृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवन्तां त्वामिहोपक्वये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायात्तरायास्य वाक्या अलक्ष्मीः उपैतुमां देवसखकीर्तिश्च मणिनाथः प्रातर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहो अभूतिमथवृद्धिं च सर्वान् निर्नुदवे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टान् నందమూరి తారక రామారావు ట్రస్ట్ భవన శంకుస్థాపన మహోత్సవ శుభకర్మణి సంభవత్యపి మంత్రలోపే తంత్రలోపే క్రియాలోపే భక్తిలోపే శక్తిలోపే శతమానం భవతి शताय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति శ్రీకాంతాయ कल्याणनिधरेर्धरेद्धिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् శుభగం శుభం शुभम्